सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृतापि कर्मशेषवशतो एतेन याता गतिम् तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः आहा दुर्जन भूरि भारमतितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीम् देवानां वदनानि वीक्ष्य परितो दद्यो भवन्तं हरे ऊचे चाम्बुजपूरमूनयिसुरा सत्यं दरिद्रावचो नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयो वारिधिम् नत्वा तं स्तुमहे जवादिति ययो साकं तवाकेतनम् ते मुग्धानिलशालिदुग्धजलधे स्थिरं गता सङ्गताः यावत्पत्पदचिन्तनैकमनसस्तावः स पातो जगुः पद्वाचं हृदये निशम्य सकल नानन्दयन्मूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम् जाने दीनदशामहं दिविशदां भूमेश भीमैर्नृपैः प्रक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलय देवाङ्गनाशावनौ मत्सेवातमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापिता स्वान्त्वेष्वीतगतेषु तावक कृप पीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत् सान्निध्य पुण्योत्तरे धन्यां देवकनन्दनामुदवः राजा सशूरात्मजः उद्भावाहावसितो तदीय सहज कंसोत सम्मानयन् नेतौ सूततया गतः पथिरते व्योमोत्थया त्वद्गिरा अस्यास्त्वामति दुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासासतु हन्तमन्तिकगतं तन्वीं नृपाणीमधान् गृह्णानश्चिकुरेषु तां खलमति शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजापर्णगिरा प्रीतोऽथ गृहान् आद्यं स्वसहजं तदापितमपि स्नेहेन नाहानसौ दुष्टानामपि देवपुष्टकरुण दृष्टा हि धीरे कदा तावत्पन्मनसैव नारद मुनिः प्रोचे स भोजेश्वरम् यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वदकृते भावी सुरप्रार्थनान् इत्याकर्णयदूनधूदुनदसो शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भता महीपतो त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भो सच्चित् सुखैकात्मकः देवक्या जठरं विवेशित विभो संस्तूयमानः सुरैः सत्वं कृष्ण विधूय रोगपटलिं भक्तिं परां देहि मे भक्तिं परां देहि मे।
सान्द्र